संस्कृतस्य पुनरपि प्रतिष्ठापनेन भारतीय संस्कृति ही पुनरुज्जीविता भवति। भारतीय संस्कृतेः पुनरुज्जीवनेन राष्ट्रस्य पुनरुज्जीवनं साधितं भवति। एका भाषा किन्तु इयं भाषा काचित् सामान्य भाषा नास्ति, विशिष्टा भाषा, अस्य वैशिष्ट्यमस्ति। वयं वदामः देवभाषा। देवभाषा इत्युक्ते देवाः परस्परं संस्कृतभाषया सम्भाषणं कुर्वन्ति इत्यर्थे नास्ति। देवभाषा इत्युक्ते या भाषा प्रकाश्यमाना अस्ति, एवं प्रकाश्यमाना भाषा देवभाषा, दिव्यति, शोभते। एवं संस्कृतस्य काचित् शोभा अस्ति, तस्य महता प्रभावेणैव प्रभाविताः प्रायः सर्वाः विश्वभाषाः। आङ्ग्लभाषा अपि संस्कृतभाषा प्रभाविता अस्ति। हृत् हार्ट्, ब्रदर् भ्राता, फादर् पिता, मदर् माता, लुक् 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 एव संस्कृतेपि लोकः। एवम् आङ्ग्लभाषायामपि संस्कृतपदानां यथेच्छम् आधिक्यमेव द्रष्टुं शक्नुमः। संस्कृतस्य प्रभावः एव नास्ति इति ये वदन्ति ते द्राविडभाषीयाः। तस्यां द्राविडभाषायामपि 35% 35% संस्कृतमेव। संस्कृतम् ओळिगा ओळिगा गेट् औट् संस्कृतम् इति बहु घोषणं कृतवान् करुणानिधि। तस्य नाम अपि संस्कृतमेव, करुणानिधि संस्कृतमेव तस्य नाम। एवं सर्वभाषासु संस्कृतं जीवति। अतः संस्कृतं जीवद्भाषा एव इत्यत्र नास्ति संशयः। किन्तु यथा पूर्वं बहूनां भारतीयानां व्यवहारभाषा आसीत्, तादृशव्यवहारभाषापदत्वं साम्प्रतं न दृश्यते, सत्यमेव। किन्तु इदानीं पुनरपि भाषायाः पुनरुज्जीवनस्य कालः समागतः, संस्कृतस्य नवोदयस्य कालः समागतः। या भाषा मध्ये तिरस्कृता आसीत्, बहुभिः निरस्ता आसीत्, यस्याः भाषायाः लक्षशः ताडपत्राणि मुगलशासकैः भस्मीभूतानि आसन्, यस्यां भाषायाम् अध्ययनमेव मास्तु इति कारणेन वेदपाठशालाः गुरुकुलशिक्षणादिकं सर्वं मेक्कोळे महोदयेन समापितमासीत्। किन्तु तस्याः भाषायाः पुनरुज्जीवनकालः इदानीं समागतः अस्ति। पूर्वं मध्येकाले संस्कृतशिक्षणम् अत्यन्तं न्यूनमासीत्। संस्कृतशिक्षणस्य, संस्कृतप्रचारस्य, संस्कृतसम्भाषणस्य ह्रासः जातः आसीत्। पुनः इदानीं सः ह्रासः समाप्तः, इदानीं पुनरुज्जीवनं समारब्धम्। NEP इति वयं वदामः, देशीय शैक्षणिकनीतिः। एवं राष्ट्रीयशैक्षणिकनीतौ नेशनल् एजुकेशन् पालिसि, तत्रापि महत्त्वभूतं स्थानं
संस्कृतस्य प्रदत्तम् अस्ति. संस्कृतमिति नाम्ना न सूचितं बहुत्र संस्कृतं संस्कृतं इति नाम परामर्शः नास्ति. किन्तु तत्र सर्वत्र अपि संस्कृतस्य एकं स्थानं कल्पितमस्ति. अतः ये अत्यंत आधुनिक वैज्ञानिक विषयान् अध्येतुं आगच्छन्ति ते अपि संस्कृताध्ययनं कर्तुं शक्नुवन्ति. IIT वा भवतु, IIM वा भवतु, एवं विभिन्न विद्यासंस्थासु अधीयानः छात्राः तेषाम् अध्ययनेन सह संस्कृताध्ययनं कर्तुं प्रभवन्ति. पुनः संस्कृतभाषया एव प्रामाणिकग्रन्थाः समुपलभ्यन्ते. तादृशविषयाः सन्ति योगशास्त्रम्, आयुर्वेदः इत्यादिकं. तत्र सर्वत्र आयुर्वेदः भवतु, योगशास्त्रं भवतु, शिल्पशास्त्रं भवतु, अर्थशास्त्रं भवतु, तादृश सर्वेपि तादृशाः विषयाः संस्कृतमाध्यमेन अध्येतुमपि सौविध्यम् आगच्छति. इतोपि किम् आवश्यकम्? न केवलं तथा, तत्र प्राथमिककक्षा आरभ्य विद्यावारिधि PhD पर्यन्तं सर्वविषयानपि संस्कृतमाध्यमेन अध्येतुम् इदानीं पाठ्यपुस्तकानां पाठ्योपकरणानां निर्माणमारब्धम्. अतः संस्कृतस्य संस्कृतछात्राणां संस्कृताध्यापकानां रोदनस्य कालः समाप्तः. तद् नास्ति, एतद् नास्ति, उद्योगः नास्ति, धनं नास्ति, वेतनं नास्ति इति रोदनस्य कालः समाप्तः. इतः परं ते सर्वे अपि महता उत्साहेन प्रयत्नं कुर्वन्ति चेत् निश्चयेन संस्कृत अध्ययनक्षेत्रे महत्परिवर्तनम् आनेतुं वयं शक्नुयाम. किं करणीयम्? किं करणीयं तदर्थं? सामान्यजनानां हृदये संस्कृतविषये अभिमान उत्पादनीय. इदानीं बहूनां मनसि संस्कृतमित्युक्ते कश्चित् वर्गस्य भाषा, संस्कृतमित्युक्ते पूजादीनां मन्त्रादीनां भाषा, संस्कृतमित्युक्ते अत्यन्तप्रौढा अत्यन्तकठिना एका भाषा इति चिन्तनं बहूनां हृदये अस्ति. तत् परिवर्तनम् आनेतव्यं. तत्रैव संस्कृत अध्यापकानां, संस्कृत अनुसन्धातॄणां, संस्कृतछात्राणां दायित्वम्. अहं केवलं मम प्रमाणपत्रप्राप्त्यर्थं संस्कृत अध्ययनं करोमि इति न चिन्तनीयं. नैव, अहं केवलं प्रतिमासं धनं प्राप्तुमेव संस्कृत अध्यापकः भवामि. नैव, अहं केवलं मम PhD प्रबन्धं समर्प्य कथञ्चिदेक PhD उपाधिं प्राप्स्यामि. नैव, अध्ययनेन सह संशोधनेन सह एवमेव अध्यापनेन सह इतोप्यधिकं किञ्चित् दायित्वम् अस्माभिः स्वीकरणीयम्. तथा एव इदानीमत्र कालडी श्रीशङ्कर कालेज् संस्कृतविभागः किमर्थम् एतादृश बहुदिनानां दीर्घपरम्परा, काचित् प्रभाषणपरम्परा समायोज्यते? एकदिनं संस्कृतदिनमिति
यत्किमपि लघुकार्यक्रमं कृत्वा स्थापयितुं शक्यते नैव। संस्कृतविभागीयाः इति कारणेन संस्कृतप्रचाराय संस्कृतपुनरुज्जीवनाय अस्माकमपि यत्किञ्चित् कर्तव्यं वर्तते इति ते चिन्तितवन्तः। अत एव संस्कृतविभागः तत्र हरिकृष्णः भवतु अथवा अन्येपि इदानीं सुवर्णिनी एवमेव श्रीलक्ष्मी एवम् अस्माकं वेण्मणि अनियन् एवं बहवः संस्कृतप्रणयिनः शास्त्ररक्षणाय अपि कार्यं कुर्वन्तः सन्ति। केवलं संस्कृतभाषाप्रचारः न पर्याप्तः, शास्त्ररक्षणमपि करणीयं। तदर्थमपि अस्मत्पक्षतः प्रयत्नः विधेयः। केवलं संस्कृतसम्भाषणवर्गैः संस्कृतस्य उपरि अभिमानवर्धनं साध्यं, संस्कृत अध्ययनाय उत्साहवर्धनं साध्यं, किन्तु शास्त्ररक्षणं न शक्यते। शास्त्ररक्षणं करणीयं चेत् शास्त्राध्ययनं, शास्त्रचर्चा, शास्त्रसंवादः, वाक्यार्थविचारः, एतादृश विभिन्नकार्यक्रमाः समायोजनीयाः तदेकपार्श्वे। सरलसंस्कृत कवितास्पर्धा, सरलसंस्कृतभाषणस्पर्धा, सरलसंस्कृत उपन्यासलेखनस्पर्धा, सूक्तानां पारायण अथवा आलापनस्पर्धा, एतादृश कार्यक्रमाः अपि आयोजनीयाः। ते सर्वेपि प्रेरिताः भवन्ति। इदानीं निश्चयेन ये संस्कृतज्ञाः, संस्कृतछात्राः, संस्कृत अनुसन्धातारः, ते सर्वेपि सम्मिल्य प्रयत्नं कुर्वन्ति चेत् निश्चयेन संस्कृतस्य अत्युत्तमः कालः पुनरागच्छति। नळन्दा, तक्षशिला, पाटलीपुत्रम् इत्यादि विश्वविद्यालयेषु संस्कृत अध्ययनमासीत्, सः कालः पुनरागमिष्यति। विश्वस्य विविधेभ्यः भागेभ्यः सहस्रशः जनाः अत्र आगत्य अधीयानः आसन्, सः सुवर्णकालः पुनः आगमिष्यति। सामान्यः अत्यन्तं समादरणीयः प्रधानमन्त्री नरेन्द्रमोदी महाशयः स्वीय मनोगत भाषणे, मन की बात मनोगत भाषणे, ह्यः परह्यः वा दिनद्वयात् पूर्वं संस्कृतस्य विषये अत्यन्तम् आदरेण, स्नेहेन, उत्साहेन भाषणं कृतवान्। अस्माकम् अभिमानस्य विषयः, इतः पूर्वमेव न आसीत्। इतः पूर्वं कति कति प्रधानमन्त्रिणः आसन् अत्र, किन्तु यः कोऽपि एकः प्रधानमन्त्री संस्कृतस्य वैभवम् उद्दिश्य तत्रापि संस्कृतप्रतिष्ठानस्य, संस्कृतभारत्याः सेवा, संस्कृतसेवाकार्यविषये एतादृशभाषणं यः कोऽपि प्रधानमन्त्री न कृतवान् आसीत्। इदानीं सः कालः अपि समागतः। सौभाग्यमस्मादपरं किमन्यत्, अस्माकं सौभाग्यस्य कालः। अतः अस्मिन् काले वयमत्र जीवामः, अस्मिन् काले वयमत्र जन्म प्राप्तवन्तः, अस्मिन् काले वयं संस्कृतक्षेत्रे स्मः इति अस्माकं सौभाग्यम्। अत एव
तत् सौभाग्यम मनसि निधाय महता आनंदेन उत्साहेन कर्तव्य प्रज्ञया संस्कृत अध्ययन अध्यापन प्रचरणादिकं वयं कुर्मः, वयमेव अधिकारिणः, वयं संस्कृतज्ञाः, संस्कृतछात्राः, संस्कृतप्रे प्रियाः, प्रणयिनः, संस्कृतकार्यं न कुर्वन्ति चेत् के कुर्वन्ति? अरबीजनाः वा, पारसीजनाः वा, पाकिस्तानीयाः वा, ते केपि न कुर्वन्ति. अस्मद्दायित्वमेव. अतः वयम् अस्माकं कर्तव्यमेव एतत् इति भावेन सर्वत्र संस्कृतं सर्वेषां संस्कृतं, सर्वत्र संस्कृतं सर्वेषां संस्कृतं इति मन्त्रं जपन्तः एतत् ध्येयवाक्यरूपेण स्वीकुर्वन्तः वयमग्रे अग्रे गच्छामः. अस्मद्दायित्वं वयं निर्वोढामः. तदानीं परिवर्तनम् अस्मत्पुरतः एव भविष्यति. इदानीं पश्यतु, इदानीं संस्कृतविश्वविद्यालयाः केन्द्रीयसंस्कृतविश्वविद्यालयाः पूर्वं न आसीत्, केवलमेक राष्ट्रीयसंस्कृतसंस्थानमासीत् देहल्यां. किन्तु इदानीं का दशा? इदानीं केन्द्रीयसंस्कृतविश्वविद्यालयः सेण्ट्रल् संस्कृत यूनिवर्सिटि, एवम् अन्यान्य संस्कृतविश्वविद्यालयाः, संस्कृतमहाविद्यालयाः, वेदपाठशालाः, वेद अध्ययनाय एकः विश्वविद्यालयः उज्जयिन्यां सान्दीपनी वेदविश्वविद्यालयः, तस्य कुलपतिः अस्माकं संस्कृतभारत्याः कार्यकर्ता, अस्माकं ज्येष्ठसोदरः सि जि विजयकुमारः तस्य कुलपतिः. पश्यतु अस्माकं सौभाग्यं, पश्यतु अत्र समाजे परिवर्तनम्. अतः परिवर्तनमारब्धम्, परिवर्तनमारब्धम्. अहमस्मि वा भवान् अस्ति वा, अहं नास्मि चेदपि भवान् न अस्ति चेदपि संस्कृतस्य परिवर्तनं, संस्कृत अध्ययन अध्यापन प्रचरणस्य नवोत्थानकालः समागतः एव. अतः वयमपि तस्मिन् यज्ञे, तस्मिन् राष्ट्रयज्ञे अस्मदाहुतिं समर्पयेम. राष्ट्राय स्वाह, राष्ट्राय इदं न मम इति भावनया वयमपि अस्मत्सेवाम् आचरामः. वदाम संस्कृतं, जयतु भारतम्. धन्यवादः महोदय. किमहं श्रूयते? श्रूयते. इदानीं कृतज्ञताप्रकाशनस्य अवसरः भवति, तदर्थं तत्र अस्माकं मञ्जुभगिनी अत्र अस्ति. परन्तु ततः पूर्वं कानिचन वचांसि वक्तुम् अहम् इच्छामि, यतोहि अयम् अस्माकं सौभाग्यस्य अवसरः. कुत इति चेत्, संस्कृतप्रचारणस्य तथा च शास्त्रसम्पोषणस्य कृते बहवः जनाः बहूनि कार्याणि तत्र वदन्नेव वर्तन्ते. परन्तु केवलं वचसि न, किन्तु कर्मणि अपि संस्कृतस्य प्रचारणं, शास्त्रपरिपोषणमपि कुर्वन्तः भवादृशः कश्चन महान्तः एव, केचन महान्तः एव अत्र अस्माकं महाविद्यालयस्य संस्कृतसप्ताहस्य प्रारम्भावसरे उद्घाटनसभायाम् आगत्य अस्मान् अनुगृहीतवन्तः इत्यत्र महतः मोदस्य विषयः नितराम् अस्माकं मनांसि मोमुद्यन्ते. अत्र ये अत्र भागं गृह्णन्ति तेषु अस्माकं महाविद्यालये संस्कृतविभागे ये छात्राः भवन्ति ते वर्तन्ते, तथा च इदानीम् अस्माकं महाविद्यालयस्य संस्कृतविभागेन सायाह्नसंस्कृतकक्ष्या प्रचार्यते. तत्तु केन्द्रीयसंस्कृतविश्वविद्यालयस्य पद्धत्या, अष्टादशी पद्धतिम् अनुसृत्य एव वयम् अत्र सायाह्नसंस्कृतकक्ष्याम् इदानीं संयोजयामः, भवामः. तत्र
केरले केरलेषु तथा च केरलात् बहिः अन्ये देशाः वर्तन्ते, तेभ्यः वर्तन्ते तत्र भागं गृह्णन्ति, तथा च भारतात् अपि बहिः अन्तर्देशीयाः छात्राः अपि अत्र सायाह्नसंस्कृतकक्षायां भागं गृह्णन्तः वर्तन्ते इति भवन्तं विज्ञापयितुम् इदानीम् अयम् अवसरः मया उपयुज्यते। एवं च अत्र ते छात्राः अपि वर्तन्ते, तेषु अयम् इयं कक्षा अयं भागः सम्भाषणभागः कियान् अवगतः, कियन्तः ते अत्र अवगच्छन्ति इति न जाने, कुत इति चेत् कक्षा तु पूर्वस्मिन् मासे एव प्रारब्धा वर्तते, अतः ते संस्कृतस्य विषये प्रारम्भमेव कुर्वन्ति इदानीं। तथापि भवतां संस्कृतसम्भाषणं तु अतीवसरलं वर्तते इत्यतः निश्चयेन ते यत्किञ्चिदपि अवगच्छन्ति स्म इत्येव वयं मन्यामहे। अत्र आगत्य अस्माकं संस्कृतसप्ताहस्य उद्घाटनं कृत्वा अस्मान् भवान् अनुगृहीतवन्तः, तदर्थं व्यक्तिपरं कर्तज्ञं प्रथमतः अहं निवेदयामि। इदानीं कृतज्ञतासमर्पणाय मञ्जु भगिनीं सम्प्रार्थयामहे। धन्यवादः। धन्यवादसमर्पणार्थं डॉक्टर मञ्जुमहाभागं सम्प्रार्थये। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां श्रीगुरुभ्यो नमः। श्रीशङ्करकलालयस्य संस्कृतविभागेन समायोजितस्य अस्य संस्कृतवाराघोषस्य उद्घाटनसभा अत्र परिसमाप्ता। अस्यां सभायां तिरुवनन्तपुरं सर्वकारीयसंस्कृतमहाविद्यालयस्य मुक्तप्राचार्यः तथा संस्कृतभाषा उपासकः डाक्टर् उन्निकृष्णन् महाभागः संस्कृतभाषायाः महत्त्वं वैशिष्ट्यम् अस्याः विस्तृतं परिपूर्णं शास्त्रं च अधिकृत्य अतीव सरलतया स्पष्टीकृतम्। मम पक्षतः, श्रीशङ्करकलालयस्य संस्कृतविभागस्य पक्षतः तथा अत्र समागतेभ्यः सर्वेषां पक्षतः डॉक्टर उन्निकृष्णन् महाभागेभ्यो हार्दिकान् धन्यवादान् समर्पयामि। धन्यवादः महोदय। तथा अत्र सम्मिलिताः ये श्रोतारः तेभ्योऽपि हार्दिकान् धन्यवादान् समर्पयित्वा विरमाम्यहम्। धन्यवादाः। नमस्कारः।